धर्मगुप् धर्मकृद् धर्मी धर्मगुप् धर्मकृद् धर्मी सदसत्क्षरम् अक्षरम् सदसत्क्षरमक्षरम् धर्मगुप् धर्मकृद् धर्मी सदसत्क्षरमक्षरम् धर्मगुप् धर्मकृद् धर्मी सदसत्क्षरमक्षरम् अविज्ञाता सहस्रांशुः अविज्ञाता सहस्रांशुः विधाता कृतलक्षणः विधाता कृतलक्षणः अविज्ञाता सहस्रांशुः विधाता कृतलक्षणः अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः अविज्ञाता सहस्रांशुः विधाता कृतलक्षणः धर्मगुप् धर्मकृद् धर्मी सदसत्क्षरमक्षरम् अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गभस्तिनेमिः सत्त्वस्थः गभस्तिनेमिः सत्त्वस्थः सिंहो भूतमहेश्वरः सिंहो भूतमहेश्वरः गभस्तिनेमिः सत्त्वस्थः सिंहो भूतमहेश्वरः गभस्तिनेमिः सत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो आदिदेवो महादेवो देवेशो देवभृद्गुरुः देवेशो देवभृद्गुरुः आदिदेवो महादेवो देवेशो देवभृद्गुरुः आदिदेवो महादेवो देवेशो देवभृद्गुरुः गभस्तिनेमिः सत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः धर्मगुप् धर्मकृद् धर्मी सदसत्क्षरमक्षरम् अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गभस्तिनेमिः सत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता उत्तरो गोपतिर्गोप्ता उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः ज्ञानगम्यः पुरातनः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृत् भोक्ता शरीरभूतभृत् भोक्ता कपीन्द्रो भूरिदक्षिणः कपीन्द्रो भूरिदक्षिणः शरीरभूतभृत् भोक्ता कपीन्द्रो भूरिदक्षिणः शरीरभूतभृत् भोक्ता कपीन्द्रो भूरिदक्षिणः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः
शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमपो अमृतपः सोमः सोमपो अमृतपः सोमः पुरुजित् पुरुषत्तमः पुरुजित् पुरुषत्तमः सोमपो अमृतपः सोमः पुरुजित् पुरुषत्तमः सोमपोऽमृतपः सोमः पुरुजित् पुरुषत्तमः विनयो जयः सत्यसन्धो विनयो जयः सत्यसन्धो जयः सत्यसन्धो दाशार्हः सात्वतां पतिः दाशार्हः सात्वतां पतिः दाशार्हः सात्वतां पतिः विनयो जयः सत्यसन्धो दाशार्हः सात्वतां पतिः सोमपोऽमृतपः सोमः पुरुजित् पुरुषत्तमः विनयो जयः सत्यसन्धो दाशार्हः सात्वतां पतिः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमपोऽमृतपः सोमः पुरुजित् पुरुषत्तमः विनयो जयः सत्यसन्धो दाशार्हः सात्वतां पतिः जीवो विनयिता साक्षी जीवो विनयिता साक्षी मुकुन्दो अमितविक्रमः मुकुन्दो अमितविक्रमः मुकुन्दोऽमितविक्रमः जीवो विनयिता साक्षी मुकुन्दोऽमितविक्रमः जीवो विनयिता साक्षी मुकुन्दोऽमितविक्रमः अम्भोनिधिर् अनन्तात्मा अम्भोनिधिरनन्तात्मा महोदधिशयो अन्तकः अम्भोनिधिरनन्तात्मा महोदधिशयो अन्तकः अम्भोनिधिरनन्तात्मा महोदधिशयोऽन्तकः अम्भोनिधिरनन्तात्मा महोदधिशयोऽन्तकः जीवो विनयिता साक्षी मुकुन्दोऽमितविक्रमः अम्भोनिधिरनन्तात्मा महोदधिशयोऽन्तकः अजो महार्हः स्वाभाव्यो अजो महार्हः स्वाभाव्यो अजो महार्हः स्वाभाव्यो जितामित्रः प्रमोदनः जितामित्रः प्रमोदनः जितामित्रः प्रमोदनः अजो महार्हः स्वाभाव्यो जितामित्रः प्रमोदनः अजो महार्हः स्वाभाव्यो जितामित्रः प्रमोदनः आनन्दो नन्दनो नन्दः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः सत्यधर्मा त्रिविक्रमः
आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः अजो महार्हस्वाभाव्यो जितामित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः जीवो विनयिता साक्षी मुकुन्दोऽमितविक्रमः अम्भोनिधिरनन्तात्मा महोदधिशयोऽन्तकः अजो महार्हस्वाभाव्यो जितामित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः अजो महार्हस्वाभाव्यो जितामित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षिः कपिलाचार्यः महर्षिः कपिलाचार्यः महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः कृतज्ञो मेदिनीपतिः महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षो त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गः कृतान्तकृत् महाशृङ्गः कृतान्तकृत् त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गः कृतान्तकृत् त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गः कृतान्तकृत् महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गः कृतान्तकृत् महावराहो गोविन्दः महावराहो गोविन्दः सुषेणः कनकाङ्गदी सुषेणः कनकाङ्गदी महावराहो गोविन्दः सुषेणः कनकाङ्गदी महावराहो गोविन्दः सुषेणः कनकाङ्गदी गुह्यो गभीरो गहनो गुह्यो गभीरो गहनो गुह्यो गभीरो गहनो गुप्तश्चक्र गदाधरः गुप्तश्चक्रगदाधरः गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः महावराहो गोविन्दः सुषेणः कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गः कृतान्तकृत् महावराहो गोविन्दः सुषेणः कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेदाः स्वाङ्गो अजितः कृष्णो वेदास्वाङ्गोजितः कृष्णो वेदास्वाङ्गोजितः कृष्णो दृढः सङ्कर्षणो अच्युतः
दृढः सङ्कर्षणोच्युतः दृढः सङ्कर्षणोच्युतः वेधास्वाङ्गोजितः कृष्णो दृढः सङ्कर्षणोच्युतः वेधास्वाङ्गोजितः कृष्णो दृढः सङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः पुष्कराक्षो महामनाः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः वेधास्वाङ्गोजितः कृष्णो दृढः सङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवान् भगः आनन्दी भगवान् भगः आनन्दी वनमाली हलायुधः वनमाली हलायुधः भगवान् भगः आनन्दी वनमाली हलायुधः भगवान् भगः आनन्दी वनमाली हलायुधः आदित्यो ज्योतिः आदित्यः आदित्यो ज्योतिरादित्यः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः सहिष्णुर्गतिसत्तमः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः भगवान् भगः आनन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः भगवान् भगः आनन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः वेधास्वाङ्गोजितः कृष्णो दृढः सङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवान् भगः आनन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः सुधन्वा खण्डपरशुः सुधन्वा खण्डपरशुः दारुणो द्रविणप्रदः दारुणो द्रविणप्रदः सुधन्वा खण्डपरशुर्दारुणो द्रविणप्रदः सुधन्वा खण्डपरशुः दारुणो द्रविणप्रदः सुधन्वा खण्डपरशुर्दारुणो द्रविणप्रदः दिवः स्पृक् सर्वदृग्व्यासो दिवः स्पृक् सर्वदृग्व्यासो वाचस्पतिरयो निजः वाचस्पतिरयो निजः दिवः स्पृक् सर्वदृग्व्यासो वाचस्पतिरयो
दिवस्पतिरयो निजः दिवस्पृक्सर्वदृग्व्यासो वाचस्पतिरयो निजः सुधन्वाखण्डपरशुर्दारुणो द्रविणप्रदः दिवस्पृक्सर्वदृग्व्यासो वाचस्पतिरयो निजः त्रिसामा सामगः साम त्रिसामा सामगः साम निर्वाणं भेषजं भिषक् निर्वाणं भेषजं भिषक् त्रिसामा सामगः साम निर्वाणं भेषजं भिषक् त्रिसामा सामगः साम निर्वाणं भेषजं भिषक् संन्यासकृच्छमः शान्तो संन्यासकृच्छमः शान्तो संन्यासकृच्छमः शान्तो निष्ठा शान्तिः परायणम् निष्ठा शान्तिः परायणम् संन्यासकृच्छमः शान्तो निष्ठा शान्तिः परायणम् संन्यासकृच्छमः शान्तो निष्ठा शान्तिः परायणम् त्रिसामा सामगः साम निर्वाणं भेषजं भिषक् संन्यासकृच्छमः शान्तो निष्ठा शान्तिः परायणम् सुधन्वाखण्डपरशुर्दारुणो द्रविणप्रदः दिवस्पृक्सर्वदृग्व्यासो वाचस्पतिरयो निजः त्रिसामा सामगः साम निर्वाणं भेषजं भिषक् संन्यासकृच्छमः शान्तो निष्ठा शान्तिः परायणम् शुभाङ्गः शान्तिदः स्रष्टा शुभङ्गः शान्तिदः स्रष्टा शुभङ्गः शान्तिदः स्रष्टा कुमुदः कुवलेशयः कुमुदः कुवलेशयः कुमुदः कुवलेशयः शुभङ्गः शान्तिदः स्रष्टा कुमुदः कुवलेशयः शुभङ्गः शान्तिदः स्रष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषभाक्षो वृषप्रियः वृषप्रियः वृषभाक्षो वृषप्रियः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः शुभङ्गः शान्तिदः स्रष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा अनिवर्ती निवृत्तात्मा संक्षेप्ता संक्षेप्ता क्षेमकृच्छिवः क्षेमकृच्छिवः संक्षेप्ता क्षेमकृच्छिवः अनिवर्ती निवृत्तात्मा संक्षेप्ता क्षेमकृच्छिवः अनिवर्ती निवृत्तात्मा संक्षेप्ता क्षेमकृच्छिवः श्रीवत्सवक्षाः श्रीवत्सवक्षाः श्रीवासः श्रीवासः श्रीपतिः श्रीपतिः श्रीमतां वरः
श्रीमताम्बरः श्रीवत्सवक्षाः श्रीवासः श्रीपतिः श्रीमताम्बरः श्रीवत्सवक्षाः श्रीवासः श्रीपतिः श्रीमताम्बरः शुभाङ्गः शान्तिदस्रष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा संक्षेप्ता क्षेमकृच्छिवः श्रीवत्सवक्षाः श्रीवासः श्रीपतिः श्रीमताम्बरः श्रीदः श्रीशः श्रीनिवासः श्रीदः श्रीशः श्रीनिवासः श्रीदः श्रीशः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीनिधिः श्रीविभावनः श्रीनिधिः श्रीविभावनः श्रीदः श्रीशः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीदः श्रीशः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीधरः श्रीकरः श्रेयः श्रीधरः श्रीकरः श्रेयः श्रीमान् लोकत्रयाश्रयः श्रीमान् लोकत्रयाश्रयः श्रीधरः श्रीकरः श्रेयः श्रीमान् लोकत्रयाश्रयः श्रीधरः श्रीकरः श्रेयः श्रीमान् लोकत्रयाश्रयः श्रीदः श्रीशः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमान् लोकत्रयाश्रयः स्वक्षः स्वङ्गः शतानन्दो स्वक्षस्वङ्गः शतानन्दो स्वक्षस्वङ्गः शतानन्दो नन्दिर्ज्योतिर्गणेश्वरः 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 स्वक्षस्वङ्गः शतानन्दो नन्दिर्ज्योतिर्गणेश्वरः स्वक्षस्वङ्गः शतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा विजितात्मा विधेयात्मा सत्कीर्तिश्छिन्नसंशयः सत्कीर्तिश्छिन्नसंशयः विजितात्मा विधेयात्मा सत्कीर्तिश्छिन्नसंशयः विजितात्मा विधेयात्मा सत्कीर्तिश्छिन्नसंशयः स्वक्षस्वङ्गः शतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्छिन्नसंशयः श्रीदः श्रीशः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमान् लोकत्रयाश्रयः स्वक्षस्वङ्गः शतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्छिन्नसंशयः उदीर्णः उदीर्णः सर्वतश्चक्षुः सर्वतश्चक्षुः अनीशः अनीशः सर्वतश्चक्षुरनीशः सर्वतश्चक्षुरनीशः शाश्वतस्थिरः
शाश्वतस्थिरः उदीर्णः सर्वतश्चक्षुरनीशः शाश्वतस्थिरः उदीर्णः सर्वतश्चक्षुरनीशः शाश्वतस्थिरः भूषयो भूषणो भूतिः विशोकः शोकनाशनः भूषयो भूषणो भूतिर्विशोकः शोकनाशनः भूषयो भूषणो भूतिः विशोकः शोकनाशनः भूषयो भूषणो भूतिर्विशोकः शोकनाशनः उदीर्णः सर्वतश्चक्षुरनीशः शाश्वतस्थिरः भूषयो भूषणो भूतिः विशोकः शोकनाशनः भूषयो भूषणो भूतिर्विशोकः शोकनाशनः अर्चिष्मान् अर्चिष्मान् अर्चितः अर्चितः कुम्भो कुम्भो अर्चिष्मान् अर्चितः कुम्भो अर्चिष्मान् अर्चितः कुम्भो विशुद्धात्मा विशुद्धात्मा विशोधनः विशोधनः विशुद्धात्मा विशोधनः अर्चिष्मान् अर्चितः कुम्भो विशुद्धात्मा विशोधनः अर्चिष्मान् अर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो अप्रतिरथः अनिरुद्धो अप्रतिरथः अनिरुद्धो प्रतिरथः प्रद्युम्नो प्रद्युम्नो अमितविक्रमः प्रद्युम्नो अमितविक्रमः अनिरुद्धो प्रतिरथः प्रद्युम्नोऽमितविक्रमः अनिरुद्धो प्रतिरथः प्रद्युम्नोऽमितविक्रमः अनिरुद्धो प्रतिरथः प्रद्युम्नोऽमितविक्रमः अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नोऽमितविक्रमः उदीर्णः सर्वतश्चक्षुरनीशः शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकः शोकनाशनः अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नोऽमितविक्रमः कालनेमिनिहा वीरः कालनेमिनिहा वीरः शौरिः शूरजनेश्वरः शौरिशूरजनेश्वरः कालनेमिनिहा वीरः शौरिशूरजनेश्वरः कालनेमिनिहा वीरः शौरिशूरजनेश्वरः कालनेमिनिहा वीरः शौरिशूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः केशवः केशिहा हरिः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः
त्रिलोकात्मा त्रिलोकेशः केशवः केशिखा हरिः कालनेमिनिका वीरः शौरिः शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिखा हरिः कामदेवः कामपालः कामदेवः कामपालः कामदेवः कामपालः कामी कान्तः कृतागमः कामी कान्तः कृतागमः कामी कान्तः कृतागमः कामदेवः कामपालः कामी कान्तः कृतागमः कामदेवः कामपालः कामी कान्तः कृतागमः अनिर्देश्यवपुर्विष्णुः अनिर्देश्यवपुर्विष्णुः वीरोऽनन्तो वीरो अनन्तो वीरोऽनन्तो धनञ्जयः धनञ्जयः वीरोऽनन्तो धनञ्जयः अनिर्देश्यवपुर्विष्णुः वीरोऽनन्तो धनञ्जयः कामदेवः कामपालः कामी कान्तः कृतागमः अनिर्देश्यवपुर्विष्णुः वीरोऽनन्तो धनञ्जयः कालनेमिनिहा वीरः शौरिः शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिखा हरिः त्रिलोकात्मा त्रिलोकेशः केशवः केशिखा हरिः कामदेवः कामपालः कामी कान्तः कृतागमः अनिर्देश्यवपुर्विष्णुः वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद् ब्रह्मा ब्रह्मण्यो ब्रह्मकृद् ब्रह्मा ब्रह्म ब्रह्मविवर्धनः ब्रह्म ब्रह्मविवर्धनः ब्रह्मण्यो ब्रह्मकृद् ब्रह्मा ब्रह्म ब्रह्मविवर्धनः ब्रह्मण्यो ब्रह्मकृद् ब्रह्मा ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः ब्रह्मज्ञो ब्राह्मणप्रियः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः ब्रह्मण्यो ब्रह्मकृद् ब्रह्मा ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महाक्रमो महाकर्मा महातेजा महोरगः महातेजा महोरगः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर् महायज्वा महाक्रतुर्महायज्वा महायज्ञो महाहविः महायज्ञो महाहविः महाक्रतुर्महायज्वा महायज्ञो महाहविः महाक्रतुर्महायज्वा महायज्ञो महाहविः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः
ब्रह्मण्यो ब्रह्मकृद्ब्रह्मा ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तव्यः स्तवप्रियः स्तोत्रं स्तव्यस्तवप्रियस्तोत्रं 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 स्तुतिः स्तोता रणप्रियः स्तुतिस्तोतारणप्रियः स्तव्यस्तवप्रियस्तोत्रं स्तुतिस्तोतारणप्रियः स्तव्यस्तवप्रियस्तोत्रं स्तुतिस्तोतारणप्रियः स्तव्यस्तवप्रियस्तोत्रं स्तुतिस्तोतारणप्रियः पूर्णः पूरयिता पुण्यः पूर्णः पूरयिता पुण्यः पूर्णः पूरयिता पुण्यः पुण्यकीर्तिरनामयः पुण्यकीर्तिरनामयः पूर्णः पूरयिता पुण्यः पुण्यकीर्तिरनामयः पूर्णः पूरयिता पुण्यः पुण्यकीर्तिरनामयः पूर्णः पूरयिता पुण्यः पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुरेता वसुप्रदः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुप्रदो वासुदेवो वसुर्वसुमना हविः वसुर्वसुमना हविः वसुप्रदो वासुदेवो वसुर्वसुमना हविः वसुप्रदो वासुदेवो वसुर्वसुमना हविः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमना हविः स्तव्यस्तवप्रियस्तोत्रं स्तुतिस्तोतारणप्रियः पूर्णः पूरयिता पुण्यः पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमना हविः सद्गतिः सत्कृतिः सत्ता सद्गतिः सत्कृतिः सत्ता सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः सद्भूतिः सत्परायणः सद्भूतिः सत्परायणः सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः शूरसेनो यदुश्रेष्ठः शूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः सन्निवासः सुयामुनः सन्निवासः सुयामुनः शूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः शूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः शूरसेनो यदुश्रेष्ठः
दुःश्रेष्ठः सन्निवासः सुयामुनः सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः भूतावासो वासुदेवः भूतावासो वासुदेवः सर्वासुनिलयो अनलः सर्वासुनिलयोनलः सर्वासुनिलयोनलः भूतावासो वासुदेवः सर्वासुनिलयोनलः भूतावासो वासुदेवः सर्वासुनिलयोनलः भूतावासो वासुदेवः सर्वासुनिलयोनलः दर्पः दर्पदो दृप्तो दर्पः दर्पदो दृप्तो दुर्धरोऽथापराजितः दुर्धरो अथापराजितः दुर्धरोऽथापराजितः दुर्धरो अथ अपराजितः दर्पः दर्पदो दृप्तो दुर्धरोऽथापराजितः दर्पः दर्पदो दृप्तो दुर्धरोऽथापराजितः भूतावासो वासुदेवः सर्वासुनिलयोनलः दर्पः दर्पदो दृप्तो दुर्धरोऽथापराजितः सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः भूतावासो वासुदेवः सर्वासुनिलयोनलः दर्पः दर्पदो दृप्तो दुर्धरोऽथापराजितः